हरि ओम नमो नमः। सर्वं वेदात् प्रसिद्ध्यति अथवा सर्वज्ञानमयो हि सा। वेदपुरुषस्य एवं भूताः सूक्तयः प्रसिद्धाः। तत्र सर्वज्ञानमयो हि सा इत्युक्ते ज्ञानस्वरूपाः। वेदशब्दस्य अर्थोऽपि विद्ज्ञाने विद्लीलाभे आदिमाध्यमेन धातूनां माध्यमेन निष्पद्यते। तत्र वेदस्यापि अंगानि वर्तन्ते। वेदस्य षडंगानि शिक्षा कल्प निरुक्त व्याकरण छंद ज्योतिषम्। तत्र उच्यते भास्कराचार्येण शब्दशास्त्रं मुखं ज्योतिषं चक्षुषी श्रोत्रमुक्तं निरुक्तं च कल्पः करौ या तु शिक्षास्य वेदस्य सा नाशिका पादपद्मद्वयं छंद आतैर्बुधैः। तत्रापि ज्योतिषं ज्योतिषविषये उच्यते लगधाचार्येण यथा शिखा मयूराणां नागानां मणियो यथा तद्वद्वेदाङ्गशास्त्राणां ज्योतिषं मूर्धनि संस्थितम्। आचार्येण उक्तं वेदाङ्गशास्त्राणां ज्योतिषं मूर्धनि शिरसि स्थितं। कथं? तस्मिन् विषये अपि उक्तं वेदास्तावत् यज्ञकर्म प्रवृत्ताः यज्ञाः प्रोक्ताः ते तु कालाश्रयेण शास्त्रादस्मात् कालबोधो यतः स्यात् वेदाङ्गत्वं ज्योतिषस्योक्तमस्मात्। इत्युक्ते ज्योतिषं वेदाङ्गं वर्तते। वेदे यज्ञाः प्रतिपादिताः। यज्ञानां कालनिर्धारणार्थं ज्योतिषस्य आवश्यकता वर्तते। नेत्ररूपेण वेदाङ्गं राजते। तत्रापि ज्योतिषशास्त्रस्यापि स्कन्धत्रयं विद्यते। सिद्धान्तसंहिता होरारूपं स्कन्धत्रयात्मकं ज्योतिषशास्त्रनिर्मलं चक्षु होराशास्त्रमनुक्तम्। सिद्धान्तस्कन्धः, संहितास्कन्धः, होरास्कन्धः। अस्य ज्योतिषशास्त्रस्य 18 आचार्याः अपि सन्ति। 18 आचार्याणामपि स्कन्धत्रयेषु तेषां ग्रन्थराशिः विद्यते। सम्प्रति न उपलभ्यते, किन्तु 18 आचार्याः यथा पञ्चसिद्धान्तिकायां पञ्चसिद्धान्ताः वर्तन्ते, तद्वत् ज्योतिषशास्त्रे सर्वेषाम् आचार्याणां ग्रन्थाः आसन्। सम्प्रति अपि उपलभ्यते क्वचित्। पाराशरतन्त्रं वर्तते, सावित्र्यसिद्धान्तः, ब्राह्मसिद्धान्तः इत्यादिरूपेण, आर्यसिद्धान्तः इत्यादिरूपेण। तत्र ज्योतिषस्य गणितं यद् वेदाङ्गं वर्तते तद् मूलरूपेण राज्यते त्रिस्कन्धेषु। किमर्थं? गणितस्य कारणात् एव संहितायाः अथ च जातकस्य होराशास्त्रस्य स्थितिर्भवति। तत्सिद्धान्तविषये उक्तं जानन जातकसंहिता सगणितस्कन्धैकदेशा अपि ज्योतिषशास्त्र विचारसारचतुरः प्रश्नेषु किञ्चित्करा या सिद्धान्तमनन्तयुक्तिविदितं नोवेत्ति वित्तौ यथा राजा चित्रमयोऽथवा सुगठिता काष्ठस्य कण्ठीरवा गर्जत कुञ्जरवर्जिता नृपचमूरप्योर्जिता स्वादिकैः रुद्यानं चितचूतवृक्षमथवा पाथो विहीनं सरा योषित प्रोषित नूतनप्रियतमा यद्वन्नभात्युच्चकैः ज्योतिषशास्त्रमिदं तथैव विविधा सिद्धान्तहीनं जगु। इत्युक्ते यदि जातकशास्त्रं संहिताशास्त्रमपि जानन्ति, किन्तु गणितस्य स्कन्धे एकदेशोऽपि न जानाति चेत् सः प्रश्नेषु सिद्धान्तगणितीय अथवा वैज्ञानिकप्रश्नेषु अकिञ्चित्करः भविष्यति। अतः तत्र सिद्धान्तस्कन्धस्य अध्ययनं करणीयमिति। पुनः तत्र सिद्धान्तस्कन्धं वारं उच्यते। किमस्ति सिद्धान्तस्कन्धम् इति? सिद्धान्तस्कन्धः अस्य कृते परिभाषा प्राप्यते भास्कराचार्येण उक्तं त्रुट्यादिप्रलयान्तकालकलना मानप्रभेदाक्रमात् चारश्च दुषदां द्विधा च गणितं प्रश्नास्तथा सोत्तरा भूधिष्ण्य ग्रहसंस्थितेश्च कथनं यन्त्रादि यत्रोच्यते सिद्धान्तः स उदाहृतोऽत्र गणितस्कन्धप्रबन्धे बुधैः। तत्र उच्यते यत् सिद्धान्तस्कन्धे त्रुट्यादि, त्रुटि इत्युक्ते
सूच्या भिन्ने पद्मपत्रे त्रुटिरित्य विधीयते। सूची माध्यमेन पद्मपत्रभेदनकालः त्रुटि कथ्यते। त्रुटिकालतः प्रलयान्तकालं यावत् गणना अत्र वर्तते। तत्र तस्मिन् विषये उक्तं तत्र सूची इदानीं कालकलना कालस्य अपि तत्र द्विविधत्वं विद्यते। यतः लोकानाम् अंतकृतकालः कालोऽन्यः कलनात्मकः। कालोऽपि द्विविधः, एकः लोकानाम् अंतकृत अन्यः कालः कलनात्मकः। तत्रापि कलनात्मकः कालः द्विविधः, एकः गणनात्मकः कालः स्थूलकालः, अन्यः सूक्ष्मः, मूर्तः अमूर्तः। प्राणादिवि मूर्तः कालः, त्रुट्यादि अमूर्तः कालः। तत्र सूच्या भिन्ने पद्मपत्रे त्रुटिरित्य विधीयते। तत्षष्ट्या रेणुरित्युक्तो तत्षष्ट्या प्राण उच्यते। एवं प्रकारेण तस्य गणना भवति। बहु तत्र बृहत् वर्तते सूक्ष्मकालस्य परिभाषासु, किन्तु अहं केवलं सङ्केतमात्रम् अत्र मया कृतं। तत्र सूक्ष्मकालस्य व्यवहारे प्रयोगः न भवति, किन्तु प्राणः भवति तस्य व्यवहारे प्रयोगः, तद् व्यवहारे ग्रहणारः वर्तते। प्राणः कथं? 10 दीर्घाक्षर उच्चारणकालो नाम प्राणः। सुखासीन स्वस्थपुरुषस्य एकश्वासोच्छ्वासान्तरवर्ती कालः प्राणः। प्राणादिवि तत्र पुनः प्राणादि मूर्तकालः। प्राणादि पुनः घटी, विघटी, नाडी, अहोरात्रं, एकं सप्ताहान्तं, पुनः पक्ष, मास, ऋतु, अनन्तरम् अयनं, गोलः, वर्षम्, आवर्षं, तत्र गौरववर्षम्। एवं प्रकारेण तत्र कालस्य वर्णनं विद्यते। पुनः मानप्रभेदः क्रमात् तत्र नवविधकालमानानाम् अपि चर्चा अत्र वर्तते। एवं प्रथममानवदैवजैव पैत्राश्च सौरेन्दव शावनानि ब्राह्मं च कालं नवभिः प्रमाणम्। इत्युक्ते नवविधकालमानानां वर्णनम् अत्र वर्तते। मानवदैवजैव मानवमानं मनोर्मानं, दैवमानं दिव्यमानं, 12,000 एकवर्षस्य मानववर्षस्य तत्र एकम् अहोरात्रं दैवानां भवति, तत् दैवमानं। जैवमानं जीव गुरुः प्रतिवर्षम् एकराशिं गच्छति। एवं प्रकारेण गुरोः भगणपूर्तिः 12 वर्षेषु वर्तते। गुरोः गतिकारणादेव संवत्सरं प्रवर्तते। पञ्चाङ्गेषु तस्य दर्शनं भवति गुरोर्गौरववर्षमानात्। पुनः 12 गुरोर्याता भगणा वर्तमानके राशिः शैता शुद्धा षष्ट्याशीरुर्विर्यादया। एवं प्रकारेण तस्य गौरववर्षसाधनं भवति। मानवदैवजैव पैत्राक्ष पैत्रमानं विधूर्तभागे पितरो वसन्तः। तत्र किमुच्यते? तत्र इन्दोः उपरि पितृदेवानां वासः वर्तते। अतः तेषां दिनं रात्रि कथं भवति? यदा तेषां मध्याह्नकालः अमावास्यायां भवति, तेषां मध्यरात्रि पूर्णिमायां भवति, सार्धसप्तमी सार्ध-अष्टमी दिवसे तेषां सूर्यास्तं सूर्योदयं च भवति कृष्णपक्षे शुक्लपक्षे। एवं प्रकारेण तत्र चान्द्रमानं सिद्ध्यति। पुनः तत्र प्रथममानवदैवजैव पैत्राश्च सौरेन्दवसावनानि। एकनक्षत्रस्य उदयात् अपर उदयं, पुनः द्वितीयदिने उदयं तत्र नक्षत्रस्य एकं नक्षत्राहोरात्रं भवति। सौरमानं रवेरेकांशभोगकालं नाम सौरदिनं। रविः प्रतिमासं स्वराशिं भोग्य अन्यराशिं गच्छति। तस्य राशिप्रवेशकालस्य नाम तत्र संक्रान्तिः वर्तते। सूर्यस्य गमनमेव तत्र संक्रान्तिरूपेण शास्त्रेषु कथ्यते। संक्रान्त्याः 12 भवन्ति प्रतिवर्षे। पुनः सौरेन्दवशावनानि उदयात् उदयं भानो भूमि शावनवासरा। एकस्मात् सूर्योदयात् अन्य अपरं सूर्योदयं यावत् एकं सावनं दिनं भवति।
एवं प्रकारेण तत्र नवविधकालमानानां वर्णनं वर्तते। कुत्रचित् दशविधमानानामपि वर्णनम् आचार्यैः कृतं। यथा श्रीपतिना तत्र आसुरमानमपि स्वीकृतम्। आसुरमानं किं, यथा देवमानं वर्तते तद्वत् आसुरमानमपि वर्तते। देव्याः सुमेरुपर्वते निवसन्ति, कुमेरुपर्वते असुराः। एवं प्रकारेण शास्त्रेषु प्रसिद्धिः वर्तते। पुनः तत्र चतुर्भिर्व्यवहार्यमानानामपि वर्णनं ज्योतिषशास्त्रे विद्यते। तेषां प्रयोगः पञ्चाङ्गेषु दृश्यते। कथम् उच्यते, वर्षाय नर्तुयुगपूर्वकमत्र शौरान् मासास्तथा च तिथयस्तुहीनां शुमानान् यत्कृच्छ्रसूतकचिकित्सितवासराद्यं तत्सावनाच्च घटिकादिकमाच्यमानान्। वर्ष अयन ऋतु वर्षायन ऋतुयुग, वर्षाणां मानम्, अयनमानं, ऋतुमानं, युगमानं, युगानां मानं तत्सौरमानेषु गण्यते। वर्षायन ऋतुयुगपूर्वकमत्र शौरान् मासास्तथा च तिथया, मास तिथि इति चांद्रमाने, मासास्तथा च तिथीनां शुमानान् यत्कृच्छ्रसूतकचिकित्सितवासराद्यं तत्र उच्यते कृच्छ्रमानं। तत् कृच्छ्र इत्युक्ते व्रतं, तथा यत्कृच्छ्रसूतक शौचाचार रूपी सूतक, शुद्धयो दुजो दशाहेन द्वादशाहेन भूमिपा वैश्या पंचदशाहेन शूद्रा मासेन शुध्यति इति तत्र सूतकविचारः धर्मशास्त्रेषु विद्यते। तत् सावनमानेन सिद्ध्यति। सूतकचिकित्सितवासराद्यं, चिकित्सादिषु तत्र औषधिग्रहणमुहूर्तानां निर्धारणं औषधिमुहूर्ते तत् सावनमानं स्वीक्रियते। चिकित्सितवासराद्यं, वासरादीनां गणना सावनमाने भवति। तत्सावनाच्च घटिका, घटी पल विपल घटिकादिकमार्क्ष्यमानात्। एवं प्रकारेण तत्र घटिकादिकमार्क्ष्यमानात् तत्र घट्यादीनां वर्णनम् आर्क्ष नक्षत्रमाने भवति। मानप्रभेदाः क्रमात् चारश्च द्विषदां ग्रहाणां चारः। तच्चारः अष्टविधत्वं तत्र सूर्यसिद्धान्ते वर्ण्यते। यथा वक्रातिवक्रा विकला मन्दा मन्दतरा समा तथा शीघ्रतरा शीघ्रा ग्रहाणाम् अष्टधा गतिः। तत्रापि पंचविधगतिः प्राप्यते। तत्रातिशीघ्रा शीघ्राख्या मन्दा मन्दतरा समा ऋज्वीति पंचधागया या वक्रा सातिवक्रगा, वक्रम शम अति वक्र। एवं प्रकारेण वक्रातिवक्रा विकला विकलात्मिका गति समागति। एवं प्रकारेण ग्रहाणां गति अष्टविधत्वं तस्य प्रयोगः पञ्चविधरूपेण भवति। यथा नवविधकालमानेषु चतुर्भिर्व्यवहार्यमानानां प्रयोगः प्रायः दृश्यते, किन्तु तद्वत् अष्टविधचारेषु ग्रहाणां चारेषु तत्र पञ्चविधचारा ग्रहाणां गतिः प्राप्यते, गतयः प्राप्यन्ते इति। पुनः मानप्रभेदः चारश्च द्विषदां द्विधा च गणितं। तत्र गणितस्य अपि द्विविधत्वं विद्यते। एतत् पूर्वं गणितेन साध्यते, अतः उक्तम् आचार्येण द्विविधगणितम् उक्तं व्यक्तमव्यक्तयुक्तं तदैव गमननिष्ठा शब्दशास्त्रे पटिष्ठः। तत्र व्यक्तमव्यक्तयुक्तं, व्यक्तगणितं पाटीगणितम्, अव्यक्तगणितं बीजगणितं। तत्र व्यक्तगणिते संकलनं, धन ऋण गुण गुणन भजन वर्ग वर्गमूल परिक्रमाष्टकं व्यस्तत्रैराशिकं व्यस्तचतुर्राशिकं क्षेत्रव्यवहार्यमानानाम् अङ्कपाशादीनां कुट्टकादिव्यवहाराणां वर्णनं तत्र अङ्कगणिते पाटीगणिते विद्यते। तद्वत् अव्यक्तसङ्ख्यानां ज्ञानम्, अव्यक्तसङ्ख्यानां गणना बीजगणिते विद्यते। तत्र योगे युति स्याच्छयोर्वा धनर्णयोरन्तरमेव योगः संशोध्यमानं समृणत्वमेति सत्तं क्षया तद्युतिरुक्तवच्च। एवं प्रकारेण तत्र संकलन व्यवकलन सूत्राणां बीजगणिते वर्णनं विद्यते। पुनः व्यक्त अव्यक्तगणितानुसारेण सिद्धान्ते सर्वा तत्र प्रक्रियाणां वर्णनं प्राप्यते। द्विविधगणितमुक्तं। पुनः मानस्य द्विषदां द्विधा च गणितं प्रश्नास्तथा सोत्तरा, प्रश्नानां वर्णनमपि वर्तते। किं गण्यं तव वैगुण्यं, वैगुण्यं तव्यतो कृथा भारकेन्दूनाम्। एवं प्रकारेण तत्र आचार्येण गोलस्वरूपप्रश्नाध्याये भास्कराचार्येण वर्णनं कृतं। तद्वत् महाप्रश्नाधिकारः इति कमलाकरेण स्वग्रन्थे प्रतिपादितः। ग्रन्थेषु सिद्धान्तग्रन्थेषु प्रश्नानां स्थितिः पुनः तेषां समाधानमपि तत्र भवति। प्रश्नास्तथा सोत्तरा भूधिष्ण्यग्रहसंस्थितेश्च कथनं। भूः पृथिव्याः स्थितिः, धिष्ण्य नक्षत्राणां स्थितिः,
ग्रहसंस्थितिश्च ग्रहाणां स्थितिः भुवोः स्थितिः इत्युक्ते लम्बांश अक्षांश आदीनां स्थाननिर्धारणं दिग्देशकालादिप्रश्नानां निर्धारणं दिग्देशकाल इति प्रश्नानां माध्यमेन पृथिव्यां कस्याश्चित् ग्रहणस्य अथ च अन्यदैवीयघटनानाम् आकाशे खगोलीयघटनानां निर्धारणं धिष्ण्यनक्षत्राणां शरविचारः उत्तरशरं दक्षिणशरं क्रान्तिरेखाता कै सदोदितनक्षत्राणि न लुप्यन्तेर्करश्मिभिः आहिर्बुद्धिमुद्गतस्त्वान् न लुप्यन्तेर्करश्मिभिः सदोदितनक्षत्राणां वर्णनं कस्मिन् अक्षांशे तेषां सदोदितत्वं सिद्ध्यति एवं प्रकारेण नगराणां वर्णनम् एवं प्रकारेण तत्र सिद्धान्ते वर्तते। पुनः उच्यते यन्त्रादि यत्र उच्यते यन्त्राणां वर्णनविषये उक्तं तस्य कृते तत्र कालिदासेन उत्तरकालामृते उक्तं नाड्याद्योजनुषि स्फुटश्च समया सङ्कोश्चयन्त्रादिभिः साध्योर्निशमत्र सायनरवे स्यादिष्टकालादपि खेटान्त्रगणितैक्यजान् स्फुटतरान् राष्ट्रादिकान् साधयेत् भावान् सन्धियुतान् गुरोस्तु कृपया साह्लादचित्तः सुधी इत्युक्ते तत्र नाड्ययन्त्रं पुनः घटीयन्त्रं जलयन्त्रम् अनन्तरं फलकयन्त्रं तत्र एतेषु तत्र चलयन्त्राणां वर्णनं कृतं। तत्र सिद्धान्ते चलयन्त्राणां वर्णनमपि अचलयन्त्राणां वर्णनमपि प्राप्यते। अचलयन्त्राणां वर्णनं वेधशालासु प्राप्यते। यथा जयपुरे सम्राट्यन्त्रं रामयन्त्रं क्रान्तिवृत्तयन्त्रं विविधराशिबलयन्त्राणां वर्णनं तत्र प्राप्यते। एवं भूताः लाल बहादुर शास्त्री मध्ये वेधशाला वर्तते तत्रापि जंतर मंतर देहल्यामपि एवं प्राप्यते काश्याम् उज्जैन्याम् अवन्तिकायाम् इति तद्वत् प्रकारेण तत्र वर्णनं प्राप्यते यन्त्राणां यन्त्रादि यत्र उच्यते। पुनः तत्र यन्त्राणां वर्णनं कृत्वा एवं प्रकारेण एवं भूताः विषयाः यदा सिद्धान्तग्रन्थेषु प्राप्यते तस्मिन् विषये उक्तं सः सिद्धान्तमनन्तयुक्तियुक्तं यन्त्रादि यत्रोच्यते सिद्धान्तः स उदाहृतोऽत्र गणितस्कन्धप्रबन्धे बुधैः एवं भूताः सिद्धान्तस्कन्धे विषयाः वर्णिताः। अतः ज्योतिषशास्त्रस्य महत्त्वपूर्णं वर्तते तत्र सिद्धान्तस्कन्धः। किमर्थम् अस्य स्कन्धस्य आधारेण एव फलिते संहितायां ये विषयाः ग्रहाणाम् उदयास्तादीनाम् अथ च ग्रहाणां वक्रत्वं मार्गत्वं कदा तत्र तस्य फलस्य वास्तविकस्थितिः भविष्यति इत्यस्य वर्णनं सिद्धान्तस्कन्धमाध्यमेन क्रियते। धन्यवादः। जयतु संस्कृतं जयतु भारतम्।